अबा मुतिन्ने माता हो अबा मुतिन्ने साधु पुत्री साधु साधु पुत्र माता हो अहम दशम कक्षायां गच्छामि किमपि न चिन्तयन्नस्मि यत् आवयोः पुत्रौ पठने चतुरौ स्तः परन्तु मम धनागमस्य माध्यमः अति न्यूनः अस्ति अनेन स्वल्पेन धनेन एतयो शिक्षागृहस्य व्यवस्था भरणपोषणादिकं कथं करवाणि इति पश्यतु पुत्र अस्माभिः सह भविष्यति स यदि परीक्षायाम् उत्तीर्णः भविष्यति चेत् वृद्धा अवस्थायाम् आवयोः माध्यमः भविष्यति पुत्र्या तु किं नवम कक्षायां जावत् पठिता इदानीं पञ्चदश वर्षयापि जाता त्रिचतुः वर्षात् अनन्तरम् एतस्या विवाहं कारयाव तदनन्तरं तु एतया गृहस्यैव कार्याणि कर्तव्यानि आम् त्वं सत्यं कथयसि सम्प्रति इयं पुत्री खुशी प्रौढा जाता त्वमेनां गृहस्य कार्यमपि शिक्षय माता अहम पठितुम इच्छा त्वं मम पुस्तकं किमर्थं पठसि मह्यं पठनं बहु रोचते
परम भवति इदानीं विद्यालयं न गच्छति तर्हि किमर्थं पठति। यदि अहं तव स्थाने भविष्यामि अहं सम्यक् क्रीडायामेव आसक्तो भवामि। परं यद्यहं तव स्थाने स्याम तर्हि अहं पठनमेव करमिष्म। पठनं तु अतीव कष्टकरं कार्यं वर्तते, अतः मयं पठनं न रोचते। यदि वयं मनसा किमपि कुर्म तर्हि किमपि कर्म कष्टं न भवति। वयं पठामः चेदेव खलु जीवने अग्रे भवामः। वयं पठामः चेदेव एव देशयम् अग्रे भवति। यद् भवति वदसि तत् किमपि मम बुद्धौ न आगतम्। अहं तु क्रीडार्थं गमिष्यामि। परन्तु त्वं विद्यालयं न गच्छसि तर्हि कथं पठसि? तदेहं करोमि, स्वयं पठामि, सर्वं करोमि पितृदेव। भवन्तं केवलं आवेदनं पत्रं पूरयतु। साधु पुत्री, साधु, करोतु। किं जातम्? अहम् एकस्मिन् विषये अनुतीर्णः अभवम्। खुशी, तव छायाचित्रम् अत्र किमर्थम्? दशमीकक्षायाः परीक्षापरिणामे खुशी सर्वोत्कृष्टा। सत्यमेतत्यत् पुत्र्या पुत्रेभ्यो क्षमा साम्प्रतम्। पुत्रद्वारा तु केवलम् एकस्य गृहस्य भरणं भवति, परं पुत्रीद्वारा तु सकलस्यापि समाजस्य सुनिर्माणं सत्पोषणं च भवति। अतः पुत्र्याः पाठनं रक्षणं श्रेयस्।